अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधौ वलयीकृतवासुकिः भगवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीं नैयायिकेन आत्मनिरूपणविषये चार्वाकाणां मतं बौद्धानां मतम् अथ च अद्वैतवेदान्तिनां मतमपि खण्डितमासीत्। इदानीं साङ्ख्यमतं खण्डयितुं प्रवृत्तः। साङ्ख्यदर्शनं साङ्ख्यमतं कथं वर्तते इत्युक्ते पुरुषः इति वर्तते, प्रकृतिः इति वर्तते। प्रकृतिः एका भवति, नित्या भवति, व्याप्या भवति, कर्त्री भवति, जडा अपि भवति। अनादि भवति किन्तु जडा। पुरुषः निष्क्रियः, किमपि कार्यं न करोति, चेतनः किन्तु चेतनत्वं तत्र वर्तते। यदा सत्वरजस्तमसा साम्यावस्था भवति प्रकृतेः तदा महत् उत्पद्यते। स एव महत्तत्वमेव बुद्धिरित्यपि अभिधीयते। स बुद्धिरेव अन्तःकरणम् इत्यपि उच्यते। बुद्धौ अहङ्कारः जायते। सात्विक अहङ्कारेण ज्ञानेन्द्रियाणि श्रोत्रचक्षुत्वक्रसनघ्राणादीनि कर्मेन्द्रियाणि वाक्पाणिपादपायोपस्थाः मनः इति एकादश इन्द्रियाणि उत्पद्यन्ते। तामसिक अहङ्कारेण तन्मात्राः पञ्चतन्मात्राः शब्दः स्पर्शः रूपः रसः गन्धः इति उत्पद्यन्ते। तेन पञ्चमहाभूताः आकाशं वायुः तेजः जलं पृथिवी इति वर्तते। तदा साङ्ख्यानां मतम् एवं वर्तते। तत्र प्रकृतिः वर्तते, प्रकृतिः विकाररूपेण परिणमति, विकाररूपेण अन्यद्रूपेण परिणमति, तदेव विकारः विकृतिः इत्यपि उच्यते। यदा मृत्तिघटादिरूपेण भवति, यदा स्वर्णं तदा आभूषणादिरूपेण भवति, तदेव अस्माकं मते तु कार्योत्पत्तेः पूर्वं प्रागभावः वर्तते, कारणं वर्तते, कारणात् कार्यम् उत्पद्यते इति। किन्तु येषां वादः एवं नास्ति। उत्पत्तेः पूर्वमपि कार्यं सत् वर्तते, कार्यं वर्तते एव, यतः स्वकारणे एव कार्यं तिष्ठति इति तेषां मतः। तदा कार्यकारणयोर्मध्ये तेषां तादात्म्यसम्बन्धः वर्तते। कारणमेव कार्यरूपेण तत्र परिणमति इति। प्रकृतिः जडस्वरूपा, पुरुषः तु चेतनः, एवम् उक्तं खलु, तदेव। तदा घटादि तदा किं वदति इदानीम् एतेन प्रकृतिः कर्त्री, पुरुषस्तु पुष्करफलासवन्निर्लेपः किन्तु चेतनः। एतेन इति पदं तु नैयायिकस्य अस्ति, तत्तु अन्ते समन्वयः भवति। प्रकृतिः कर्त्री, कर्त्री इत्युक्ते तत्र यः कर्ता खलु प्रकृतिरेव करोति, जडापि प्रकृतिरेव करोति सर्वत्र। पुरुषः यद्यपि चेतनः, सः पुष्करफलासवन् निर्लेपः। पुष्करम् इत्युक्ते पद्मपत्रमिव निर्लेपः भवति, किन्तु चेतनः, चेतनत्वं तत्र वर्तते। तत्र किमर्थं पुरुषः चेतनः, तस्य कारणत्वं कृतेः कारणत्वं कार्यस्य नास्ति नोक्तम् इति चेत् तेषां यदा दृष्टं करोति, कारणमेव कार्यरूपेण परिणमते, कार्यस्य कारणस्य च अभेदः वर्तते। तत्र अस्माकं इदानीं उत्पत्तिः विनाशः इति नास्ति, आविर्भावः तिरोधानः इत्येव वर्तते। एवं यदि कार्यकारणयोः अभेदः स्यात्, तदेव तादात्म्यसम्बन्धः स्यात्, कार्यनाशे सति कारणस्यापि नाशः स्यात्। अतः कार्यकारणयोः अभेदात् कार्यनाशे सति कार्यरूपतया तत्र तन्नाशः अपि, यः कारणकर्ता यदि भवेत् चेतनः, तस्यापि नाशः स्यात् इति तस्य अकारणत्वम्। अतः पुरुषे तत्र कारणत्वं न उच्यन्ते साङ्ख्याः। बुद्धिगतचैतन्य अभिमान अन्यथा अनुपपत्य तत्कल्पनं भवतु। यदि पुरुषः चेतनः किमपि करोति नास्ति चेत् पुरुषस्य कल्पना किमर्थम् आवश्यकं नास्ति खलु। इत्युक्ते बुद्धौ यः वर्तते चैतन्य अभिमानः, अभिमानः इत्यस्य अर्थः एवं भवति, यत् नास्ति तत् अस्माकं समीपे अस्ति इति चिन्तनमेव अभिमानः भवति। यदा उदाहरणार्थं पश्यामः, रात्रौ रज्जौ सर्पभ्रान्तिः अस्माकं भवति इति वदामः। यदि वदामः चेत् किं भवति, यदि प्रपञ्चे सर्पः इति एकः स्यात्, या सर्पस्य ज्ञानम् अस्माकं स्यात्, केनापि उक्तं स्यात्, तदेव खलु रज्जौ सर्पस्य भ्रान्तिः भवति। सर्पः एव नास्ति इति चेत् रज्जौ सर्पस्य भ्रान्तिः भवति वा? न भवति। तदैव बुद्धिगते चैतन्य अभिमानम् इत्युक्ते चैतन्यं कुत्रापि वर्तेत, तदेव खलु तस्य चैतन्यस्य अभिमानं बुद्धौ भवितुम् अर्हति। अतः
चैतन्य अभिमान अन्यदा अनुपपत्य यदि पुरुषस्य कल्पना नास्ति चेत् बुद्धौ चैतन्य अभिमानः न भवेत् अनुपपत्तिः स्यात् अत एव तत्कल्पनं तस्य कल्पनम् एवं आसीत् बुद्धिश्च प्रकृतेः परिणामः बुद्धिः प्रकृतिरेव बुद्धिरूपेण परिणमति सैव महत्तत्त्वम् अन्तःकरणम् उच्यते सा बुद्धिरेव महत्तत्त्वम् इति अन्तःकरणम् इति अपि उच्यते तत् सत्त्व असत्त्वाभ्यां पुरुषस्य संसार अपवर्गो तत् सत्त्व बुद्धेः सत्त्वसम्बन्धात् सम्बन्धादेव पुरुषस्य संसारः वर्तते यदि बुद्धेः सम्बन्धाभावात् संसर्गाभावात् पुरुषस्य अपवर्गः मोक्षः सिद्ध्यति इत्युक्तम् यदि बुद्धेः पुरुषस्य वास्तविकः सम्बन्धः वर्तते वा इत्युक्ते वास्तविकः सम्बन्धः नास्ति यदि उदाहरणार्थं वयं पश्यामः दर्पणम् अस्ति दर्पणे मलिनिमा अस्ति यदि अग्रे यः दृश्यमानः पुरुषः अग्रे यः वर्तते सः अग्रे वर्तते तस्य मुखमपि मलिनमिव दृश्यते भासते किन्तु दर्पणेन सह पुरुषस्य सम्बन्धः वास्तविकः सम्बन्धः वर्तते वा इत्युक्ते न वर्तते अवास्तविकः सम्बन्धः एव वर्तते किन्तु दर्पणस्य मलिनेन सह तु वास्तविकः सम्बन्धः दृश्यते एव तदेव बुद्धिसत्त्वे तत्र पुरुषस्य बुद्धेन सह संसर्गेण भवतु तत् अतात्विकः सम्बन्धः एव अस्वाभाविकः सम्बन्धः एव भवतु तथापि यदा बुद्ध्या सह अतात्विकः सम्बन्धः अपि पुरुषस्य संसारं कल्पयति यदि अतात्विकः सम्बन्धः नास्ति चेत् तात्विकः सम्बन्धः अपि नास्ति चेत् अपवर्गः सिद्ध्यति तस्या एव इन्द्रियप्रणालिकया परिणतिः ज्ञानरूपा घटादिना सम्बन्धः तस्याः एव बुद्धेः एव इन्द्रियप्रणालिकया इन्द्रियाणाम् अधिरूढा सति बुद्धिः क्या करोति विषयसमीपं गच्छति परिणमति विषयरूपेण घटरूपेण पटरूपेण किमपि अस्ति विषय आकारात्मकः सम्बन्धः एव अत्र परिणतिः इति उच्यते स एव ज्ञानम् इत्यपि उच्यते विषयाकारेण आकारितम् इन्द्रियवृत्तिरूपं ज्ञानं बुद्धेः एव धर्मः तदेव वर्तते तस्या एव इन्द्रियप्रणालिकया परिणतिः ज्ञानरूप घटादिना सम्बन्धः पुरुषे कर्तृत्व अभिमानः बुद्धौ चैतन्य अभिमानश्च भेदाग्रहात् भेदः न स्वीक्रियते अस्माभिः यतः पुरुषे चेतनत्वम् अस्ति किन्तु कर्तृत्वं नास्ति बुद्धौ कर्तृत्वम् अस्ति किन्तु चेतनत्वं नास्ति किन्तु क्या भवति पुरुषे कर्तृत्व अभिमानः यदा दर्पणे यदा मलिनमिव दृश्यते तदैव यदा स्वच्छदर्पणमेव भवतु तत्र पुरुषस्य यदा दर्पणे प्रतिबिम्बः स्यात् तदा पुरुषः किं चिन्तयति अहं करोमि इति चिन्तयति एवं पुरुषे कर्तृत्वाभिमानः बुद्धिः क्या चिन्तयति सः अहं चेतनवती मयि चेतनम् अस्ति इत्यपि चिन्तयति अतः बुद्धेः पुरुषस्य च यद्यपि अतात्विकः सम्बन्धः तत्र भेदस्य अग्रहः भवति भेदं स्वीकर्तुं न शक्यते अतः मम इदं कर्तव्यम् इति वदन्ति मम इदं कर्तव्यम् इत्युक्ते तत्र मदंसः पुरुष उपरागः बुद्धेः पुरुष उपरागः यदा दर्पणे पुरुषस्य प्रतिबिम्बः भवति तदा मम इदं कर्तव्यं मम इति अस्मिन् शब्दः तत्र मदंशः भवति इदम् इति बुद्धेः स्वच्छतया तत् प्रतिबिम्बात् अतात्विकसम्बन्धे वर्तते इति चेदपि बुद्धौ स्वच्छदर्पणवत् बुद्धौ यदा पुरुषस्य प्रतिबिम्बः स्यात् तदा पुरुष उपरागः तदा भवति तदैव दर्पणस्य एव मुखोपरागः दर्पणस्य किं भवति चेतनत्वं मयि अस्ति इति तस्यापि भवति बुद्धेः अपि भवति इदम् इति विषय उपरागः यदा इन्द्रियप्रणालिकया परिणतिभेदः तात्विकः यदा इन्द्रियम् अस्ति इन्द्रियाधिरूढा बुद्धिः यदा परिणमति विषयरूपेण विषयसमीपेन तदा तु तात्विकसम्बन्धः वर्तते
पुरुषस्य यदा बुद्ध्या सह अतात्विकः सम्बन्धः तदैव विषये सह अपि अतात्विकः एव सम्बन्धः। यदा निःश्वास अभिहतदर्पणस्यैव मलिनिमा कर्तव्यम् इति व्यापारांशः। यदा दर्पणम् अस्ति, दर्पणे यदा अस्माकं निःश्वासः जायते चेत् यदा बाष्पः वर्तते तत्र बाष्पवत् मलिनं दृश्यते खलु, तदा यद्यपि पुरुषेण कृतम् आसीत् निःश्वासः उच्छ्वासनिःश्वासः, स तु दर्पणे एव वर्तते, दर्पणेन सह सम्बध्यते, तत्तु तात्विकसम्बन्धः एव मलिना तु दर्पणेन तात्विकः निजसम्बन्धः एव सत्यसम्बन्धः एव खलु वर्तते तत्र। तदैव कर्तव्यम् इति व्यापारांशः। मम इदं कर्तव्यं, मम इति पुरुषांशः, इदम् इति विषयांशः, कर्तव्यम् इति व्यापारांशः। तेन अंशत्रयवती बुद्धिः, एवं बुद्धिः अंशत्रयेन युक्ता भवति। तत्परिणामेन ज्ञानेन पुरुषस्य अतात्विकः सम्बन्धः इत्युक्ते तत् एवं परिणामेन विषये सह यदा बुद्धिः परिणमते तत् ज्ञानम् इति उच्यते, तदेव ज्ञानम् इति उच्यते। तज्ज्ञानेन पुरुषस्य अतात्विकः सम्बन्धः, तात्विकः वास्तविकः सम्बन्धः नास्ति, अवास्तविकः सम्बन्धः एव वर्तते। दर्पणस्य मलिनेव मुखस्य उपलब्धिः उच्यते। यदा दर्पणस्य मलिना, दर्पणे यदा मलिना दृश्यते तदैव पुरुषस्य मुखस्य मुखमपि तत्र वर्तते। यदा मुखं तत्र प्रथमं दृष्टं खलु, यदि दर्पणं मलिनम् अस्ति चेत् मुखमपि मलिनमेव दृश्यते खलु, तदैव पुरुषस्यापि तत्र एवं दृश्यते, तदेव उपलब्धिः इत्यपि उच्यते। यदा ज्ञानवत् सुखदुःख इच्छाद्वेषधर्माः अपि बुद्धेरेव, यदि बुद्धिः एव कर्त्री, यत्र कृतिमत्वं वर्तते तत्रैव धर्माधर्मौ जायेते, धर्माधर्मेणैव सुखदुःखादिकं भवति, तदेव खलु। यत्र ज्ञानमस्ति तत्रैव कृतिः भवति खलु, अतः एतत् सर्वमपि बुद्धेरेव इति चेत् तत्र ते वदन्ति कृतिसामानाधिकरण्येन प्रतीतेः कर्त्री, अतः एवं समानाधिकरण एता सर्वेषामपि कर्त्री इति समानाधिकरण्यम् अस्ति खलु, इत्युक्ते न च बुद्धिः चेतना परिणामित्वात्, तदा बुद्धिः किन्तु चेतना नास्ति, तत्र चेतना नास्ति, यतः चेतना नास्ति अतः बुद्धिः विकृतिरूपा, प्रकृतेः एव परिणतिरूपं खलु बुद्धिः, परिणामित्वात् यत् तेषां मते यत् परिणामम् आप्नोति स तु चेतना न भवति, चेतना तु नित्यः एव भवति इति उक्ते इति मतम् अपास्तम् इति तेषां मतम्। एवं विधया तदा उच्यते कृत्य अदृष्टभोगानामिव चैतन्यस्यापि समानाधिकरण्यप्रतीतेः तद्भिन्ने मानाभावाच्च नैयायिकवादः एतेन इति उक्तं खलु तत्र। तेन कृति अदृष्टभोगानामिव, यदि कृतिमत्वेन अदृष्टम् अदृष्टेन भोगम् अनुभवति एवमेव समानाधिकरणम् उच्यते, तत्र चैतन्यस्यापि अधिकरणं समानाधिकरणं वर्तते खलु, तद्भिन्ने यदि चेतना एव नास्ति चेत् तद्भिन्ने मानाभावाच प्रमाणं किञ्चिदपि नास्ति खलु। यतः स पुरुषः वदति खलु, घटमहं जानामि, अहम् इदं करोमि इत्यादिकं वदति खलु, अतः कर्तृत्वादयः धर्माः पुरुषे औपाधिकः एव भवेत्, किन्तु वर्तते वा न वा, वर्तते खलु। चेतनोऽहं करोमि इति प्रतीतिः चैतन्यासे भ्रमः तदापि वर्तते, चैतन्यासे अहं करोमि इति प्रतीतिः वर्तते खलु, तत्तु भ्रमः एव। तदा नैयायिकः तदा कृत्यं से किं न नश्यते, वयमपि वदामः कृत्यं से भ्रमः भवतु, प्रकृतेः कृतिमत्वं नास्ति, भ्रम एव तत् इत्युक्ते। अन्यथा बुद्धेर्नित्यत्वे मोक्षाभावः, अन्यथा एवं यदि न वदामः, पुरुषे औपरिमे कर्तृत्वं न वदामः, तदा बुद्धेः एव सर्वमिति वदामः। भवताम् उक्तं बुद्धिः न चेतना परिणामित्वात् इति उक्तं खलु, भवता अत्र बुद्धेः सामान्याधिकरण्यं यथा स्वीकृतं तदा पुरुषस्यापि तथा तस्यापि औपाधिकेन एव तत्र सामानाधिकरण्यं वर्तते एव खलु। अन्यथा यदि बुद्धिः नित्यत्वे, यदि बुद्धेः नित्यत्वं वर्तते चेत् मोक्षाभावः, प्रपञ्चे मोक्षः न स्यात्, बुद्धिः सर्वदा वर्तते। यदा बुद्धिः सत्त्वमेव
संसारः इत्युक्तं बुद्धि असत्त्वमेव अपवर्गः इत्युक्तं सर्वदा बुद्धिसत्त्वं वर्तते चेत् तत्र मोक्षः न भवति अनित्यत्वे यदि बुद्धिः नास्ति अनित्यम् इदानीमेव यावत्पर्यन्तं बुद्धेः उत्पत्तिः न स्यात् तावत्पर्यन्तं संसारः न भवति संसारः कदा आरभ्यते इत्युक्ते बुद्धेः अनन्तरमेव उत्पद्यते तत्पूर्वमपि संसारः वर्तते चेत् अन्यदा संसारः कथं वर्तते बुद्धेः उत्पत्त्यर्थं कः वर्तते इत्यादि प्रश्नाः भवन्त्येव अतः अनित्यत्वे तत्पूर्वं संसार आपत्ति संसारः एव न भवति अस्माकं तु संसारः अनादि इति वर्तते पुनः प्राग्जन्म इति वर्तते यदि बुद्धिः एव कर्त्री सः अनित्यत्वं नाम कदापि सृष्टिः बुद्धेः सृष्टिः प्रथमं स्यात् बुद्धिः भवति इति चेतेव खलु संसारः वर्तते अतः अनित्यत्वे तत्पूर्वं बुद्धेः सृष्टेः पूर्वं बुद्धेः उत्पत्तेः पूर्वं सृष्टिः तत्र न स्यात् ननु अचेतनायाः प्रकृतेः कार्यत्वात् बुद्धेः अचेतनत्वम् अतः बुद्धिः अचेतना प्रकृतेः परिणामः एव खलु प्रकृतेः एव कार्यं खलु अतः बुद्धेः अचेतनत्वम् इत्युक्ते कार्यकारणयोः तादात्म्यात् तत्र कार्यकारणयोः अस्माकं मते तादात्म्यं वर्तते चेत् न एकवारः पुनः किं वदति इति अग्रे पश्यामः धन्यवादाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।